परिवृतं ब्रह्मोदारु स्मरामि जगन्नाथ स्वामी चिन्तयित होमोदयात्। ॐ कदाचित् कालिन्दी तटविपिनो सङ्गीत करगो मुदाभिर्भगन स्वामी कमला मधुको रवा शम्भो मरपति गणेशार्चित वैकुण्ठस्पद जगन्नाथ स्वामी नन्दपतगामि भवतु मे जय जगन्नाथ। ततो श्रीक्षेत्र ततो श्रीक्षेत्रतीत सर्वदेवेभ्यः स्वाहा श्रीक्षेत्रतीत समस्त देवताभ्यः स्वाहा तुलसी क्षेत्रतीत समस्त देवता स्वाहा तुलसी क्षेत्रतीत विरजा क्षेत्रतीत समस्त देवता स्वाहा विरजा क्षेत्रतीत अर्क क्षेत्रतीत समस्त देवता स्वाहा अर्क क्षेत्र। ओम अम्बे अम्बे गम्बालिके नमः स्वसत्य सुख सुखदीर्घां कपिलवासिनी भगवती मा ग्रामदेवती बासंती देवी स्वाहा बासंती देवी भगवती मा पार्वती देवी स्वाहा पार्वती देवी भगवती मा बुढ़ी जागो स्वाहा बुढ़ी जागो भगवती मा थानपति देवी स्वाहा थानपति भगवती मा जंजाली देवी स्वाहा जंजाली देवी भगवती मा अष्टमी देवी स्वाहा ग्रामदेवती सर्वे पंच भगिनी होमेन संतुष्ट भव अधिष्ठाय देवी मा विरजा देवी स्वाहा विरजा देवी नमः। ततो झंकड़वासिनी मा सरला देवी स्वाहा सरला देवी नमः। वाग्देवी मा सरस्वती देवी स्वाहा सरस्वती देवी नमः। ओम महालक्ष्मी च विधिमय विष्णुपत्नी च धीमहि तन्नो महालक्ष्मी स्वाहा महालक्ष्मी देवी नमः। ओम संकष्टमा वधु कृष्णवधु नारवधु स्वाहा मा दुर्गा दुर्गे दुर्गतिना दुर्गा देवी नमः। ओम क्रीं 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 ह्रीं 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 क्रीं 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 ह्रीं ह्रीं दक्षिणकालिकाय क्रीं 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 ह्रीं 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 दक्षिणकालिकाय स्वाहा इदं दक्षिणकालिकाय नमः। ततो श्री वृंदावती स्वाहा वृंदावती देवी नमः। तुलसी देवी स्वाहा तुलसी देवी नमः। ପୂର୍ବ ପଶ୍ଚିମ ଚାରିପଟ ସେପଟେ ବସିଲେ ଦେଇ ହେଉନି ନା ଏତେ ପାଖ କୁଆଡ଼େ ଦକ୍ଷିଣରୁ ହେଲେ ସାଡ଼ୁ ଘଣ୍ଟା ଇଆଡ଼ୁ ହେଇ ସାଡ଼ୁ ଗଲା। ତତୋ ଭଗବତୀ ଉତ୍ତିଷ୍ଠ ପୁରୁଷଂ ଶମ୍ଭୁ ଭୟମେ ସମ୍ପତ୍ତି ଯଦି ଶକ୍ତିମସ୍ୟ ସଙ୍କଟମୋଚନୀ ମା ତାରିଣୀ ଦେବୀ ସ୍ୱାହା ମା ତାରିଣୀ ଦେବୀ ନମଃ। ମା ମଙ୍ଗଳା ଦେବୀ ସ୍ୱାହା ମା ମଙ୍ଗଳା ଦେବୀ ନମଃ। ମା ବରଦୁର୍ଗା ଦେବୀ ସ୍ୱାହା ବରଦୁର୍ଗା ଦେବୀ ନମଃ। ସନ୍ତୋଷୀ ମାତା ସ୍ୱାହା ସନ୍ତୋଷୀ ମାତା ନମଃ। ततो ग्राम ततो पार्श्वस्थ देवता वितर्थ होम कर्मारंभ सर्व ततो पूर्ण फल प्राप्त्यार्थे यज्ञ कुंडे नडिया दवा पूर्ण फल प्राप्त्यार्थे दिन कटुली ओम जा फली निर्जा फली पुष्पाया पुष्पिणी बृहस्पति मुंदता स्थान श्रीफल दलेन श्री हनुमान देवता संतुष्ट भव सर्वे ग्रामवासिनां वरदो भव यस्य क्रियते श्री हनुमान देवता पूजा। ସେଠି ଛଡ଼ା ହେବନି ଅସୁବିଧା କ'ଣ ଢଳେଇ ନଡ଼ିଆଟା। ଓಂ ଲୋକାଭିରାମ ରସରଙ୍ଗଧରಂ ରାଜୀବନେତ୍ରಂ ରଘୁବଂଶନାଥಂ କାରୁଣ୍ୟରୂପಂ କରୁଣାକରତಂ ଶ୍ରୀରାମଚନ୍ଦ୍ରಂ ଶରଣं ପ୍ରପଦେ। श्रीराम श्रीराम दूता विद्महे वायुपुत्रा धीमहि तन्नो कपि प्रचोदयात् स्वाहा। श्री हनुमान देवताभ्यो नमः। पार्श्वस्थ सर्वदेवादेवी दद्यात्। ॐ श्रीराम सेवकं हरि आर्त्यार्थ विनाशकं भक्ताभीष्टं फलदात्रे नमामि वायुनन्दनं लोकाभिरामं रसरङ्गधरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरतं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ इदं ततो त्र्यम्बकं जयामहे सुगन्धि पुष्टिवर्धनं रूपारूपविबन्धनान् मृत्युर्मुखे नमः शिवाय महारुद्राय अखण्डेश्वराय स्वाहा अखण्डेश्वराय। ओम नमस्कार करନ୍ତି ନା ବସିକି ଚକାମିଟି ପକେଇବ। ओम नमः शिवाय धवलेश्वराय स्वाहा धवलेश्वराय नमः। ओम नमः शिवाय लिंगराजाय स्वाहा लिंगराजाय नमः। ओम नमः शिवाय गुप्तेश्वराय स्वाहा गुप्तेश्वराय नमः। ओम नमः शिवाय बैद्यनाथेश्वराय स्वाहा बैद्यनाथेश्वराय नमः। ओम नमः शिवाय पुरुषेश्वरी लोकनाथेश्वराय स्वाहा लोकनाथेश्वराय नमः। ओम नमः शिवाय धारेश्वराय स्वाहा धारेश्वराय नमः। ओम नमः शिवाय नाथेश्वराय स्वाहा नाथेश्वराय नमः। ओम नमः शिवाय नागेश्वराय स्वाहा नागेश्वराय नमः। ओम नमः शिवाय रत्नेश्वराय स्वाहा रत्नेश्वराय नमः। ओम सामेश्वर नमः शिवाय सामेश्वराय स्वाहा सामेश्वराय नमः। नमः शिवाय रामेश्वराय स्वाहा रामेश्वराय नमः। नमः शिवाय अष्टलिंगेश्वराय स्वाहा अष्टलिंगेश्वराय नमः शिवाय वृद्धलिंगेश्वराय स्वाहा वृद्धलिंगेश्वराय। ततो सर्वरुद्रपित्यर्थे एकमन्त्र होमो नमस्तु रुद्रमान्नवः सतदेश नवाभ्यामुतदे नमः सर्वे काशरुद्रवे स्वाहा सर्वे रुद्राय नमः। छड़ेगला जे देखिए बाटे देवा ठाकुर प्रभु सर्वे काशरुद्रभ्यो नमः। ततो श्रीफल जलदानं समर्पयामि। कर्पूर दिउन आळतीरे गोटे बेसी नୁହେଁ 3-4 ଟା। ओम या फळे या फळे। ତମ ହଁ କାଢ଼ିଦେ କାଢ଼ିଦେ ଏକାଥରେ। ଏଠି ମୁଁ ନଡ଼ିଆ ଖଣ୍ଡ ଖଣ୍ଡ ରଖିଛି, ଭୋଗ ଦେଇଦେବି, ତା ଗୋଳେଇ ଦେଇକି ଛୁଆଙ୍କୁ ଦେଇଦେବ। ମେଘ ଆସୁଛି, ଆଗରୁ କାଢ଼ିଦେ। ତ ସେ ରହିଲା ଭୋଗ ପଛରେ ଇଏ ହେଇସାରିଲେ ସେ ଗୋଳା ସେ ଦେଲାନି କି କଦଳୀ ପଟ ଦେଲାନି କି କହିଲା। ହଁ ସେ ବା କଦଳୀ ହଁ ସେ ଦେଇଥିଲା ମହାଦେବ ପାଖକୁ ସକାଳୁ, କାଲି ଦେଇଥିଲା ଦିଟା, ମୁଁ ଆଣିକି ଆଜି ଯୋଉ ଦେଇଥିଲା ସେ ଦେଇଦେଇଛି କାହାକୁ। ଆଉ ସେ ତଳ କଞ୍ଚା ଥିଲା, ଗୋଟେ ଭେଳା ଟିକେ। ओम श्री श्री राम जय राम संकट मोचन जय हनुमान। ओम इदं विष्णु विचक्रम प्रधान पदं समनमस्व स्वाय भट्ट महापुरुषाय नमः। ओम इदं विष्णु विचक्रम प्रधान पदं समनमस्व महापुरुष अनंत देवाय नमः। नमो भगवते वासुदेवाय स्वाय भगवते वासुदेवाय नमः। ओम ऐं ह्रीं श्रीं आपद उद्धारण सर्वविघ्न निवारण स्वाय भट्टवरवाय नमः। ओम क्लीं गुरुदेवाय स्वाय गुरुदेवाय नमः। ओम सूर्यनारायण स्वाय सूर्यनारायण नमः। ओम अग्निवैश्वानर स्वाय अग्निवैश्वानराय नमः। ओम वास्तुपुरुषाय स्वाय वास्तुपुरुषाय नमः। नमो संभवाय च मयधवाय च नमः शिवाय च शिवतर शिखिनाय तद्वति वास्तुपुरुषाय स्वाय वास्तुपुरुषाय नमः। ओम विश्वकर्मान ଏଥିରେ ସବୁ ପଡ଼ିଦେବେ ନା ଟିକେ ଥିବ? ଏଇଟା କାହାର? ତମରି ଥାଉ, ଆଉ ସେଥିରେ ବା ତାକୁ ପଡ଼ିଲି, ଆକୁ ଅଧା ପଡ଼ି ସାରିଲିଣି। ଏଇଟା ଫୁଲ ଥିଲା ନା? ହଁ ସେଟା। ଓଁ ତତୋ ପବିତ୍ର ପୁଣ୍ୟ ଶ୍ରାବଣ ମାସର ପ୍ରଥମ ଶ୍ରାବଣ ମାସର ସଂକ୍ରାନ୍ତି ବିହିତ ଶ୍ରାବଣ ମାସର ସଂକ୍ରାନ୍ତି ବିହିତ ହୋମାଦି ହୋମ କର୍ମ ସମୟ ଶ୍ରୀ ହନୁମାନ ପବିତ୍ର ଶ୍ରାବଣ ମାସ ଶୁକ୍ଳପକ୍ଷ ତୃତୀୟା ତିଥି ଭୃଗୁବାସରେ ସର୍ବେ ନାଗସ୍ୟ ଗୋତ୍ରାଂ ଗ୍ରାମବାସୀର ମଙ୍ଗଳ ଇଷ୍ଟ ଦେବତା ପୂଜନ କର୍ମ ସମୟ ସ୍ୱ ଇଷ୍ଟ ଦେବତା ହନୁମାନ ଦେବତା ସର୍ବ ବିପଦ ରକ୍ଷା ନିମିତ୍ତାର୍ଥം ଗ୍ରାମବାସୀଙ୍କ ମନସ୍କାମନା ପୂର୍ଣ୍ଣ ନିମିତ୍ତାର୍ଥം ସଂକ୍ରାନ୍ତି ବିହିତ ହୋମ କର୍ମ ସମୟ ସର୍ବଦେବେଭ୍ୟ ସ୍ୱାହା ଇଦं ସର୍ବଦେବେଭ୍ୟୋ ନମଃ। वैशाखादि द्वास मासेभ्यो स्वाहा द्वास मासेभ्यो नमः। वसंतादि षड ऋतुभ्यो स्वाहा षड ऋतुभ्यो नमः। पृथिव्यादि पंचमहाभूतेभ्यो स्वाहा पंचमहाभूतेभ्यो नमः। वृक्षां चतुर्भुजाय स्वाहा चतुर्भुजाय नमः। सत्य त्रेता द्वापर कलि चतुर्युगाय स्वाहा चतुर्युगाय नमः। मेषादि द्वास राशिभ्यो स्वाहा द्वास राशिभ्यो नमः। सप्तविंशति नक्षत्रेभ्यो स्वाहा सप्तविंशति नक्षत्रेभ्यो नमः। प्रतिभादि पंचदश तिथिभ्यो स्वाहा पंचदश तिथिभ्यो नमः। अर्कादि सप्तवासरे स्वाहा अर्कादि सप्तवासरे स्वाहा अर्कादि सप्तवासरे स्वाहा अर्कादि सप्तवासरे नमः। सर्वदेव तत्व सर्वदेवेभ्यो स्वाहा सर्वदेवेभ्यो नमः। सर्वदेवेभ्यो स्वाहा सर्वदेवेभ्यो नमः। एतत् प्रधान देवता श्री हनुमान देवता स्वाहा नमः। हं हनुमत रुद्रात्म हुं पट स्वाहा हनुमंत देवाय नमः। नमो भगवते विचित्र वीर हनुमंता क्रों क्रों चतुरं गौरं कापसा ह्रीं ओं स्वाहा हनुमंत देवाय नमः। ततो यज्ञ पुरुषाय स्वाहा यज्ञ पुरुषाय नमः। स्वर्गमर्त्य पाताल अश्विनी कुमार स्वाहा अश्विनी कुमाराय नमः। ततो 33 कोटि जोग जोगिनी स्वाहा ततो ହଉ ଗୋଟେ ହୁଳହୁଳି ଦିଅ। ଓମ୍ समर्पयामि। कर्पूरपुरेण मनोहारेण सुवर्णपाद्य। ଉଠି ହବ ନା ଖାଲି ପବନ ହେଉଛି ଯୋଉ ବାବା। ଆଉ ମାସେ ଖଣ୍ଡ ଗଲେ ତାପରେ ଆସ୍ତେ ଆସ୍ତେ ନାଇଁ। ଭଲ ଧରିଲେ ଉପରକୁ ଗଲାଣି। ବଜା ଘଣ୍ଟା। ଓ ଆଉ ନଡ଼ିଆ କଥା ନୁହେଁ, ଏଇ ରଡ଼ରେ ଦେଇଦେବା ଧୂଆଁ ଝୁଣା। ଅଗ୍ନି ଶାନ୍ତି, ପୃଥିବୀ ଶାନ୍ତି, ଆପଣ ଶାନ୍ତି। ଟିକେ ଶାନ୍ତି କରିଦିଏ, ତାପରେ ଏଇଥିରେ ଝୁଣା ଗଚ୍ଛତ ଭଗବାନ ଅଗ୍ନି ସ୍ୱସ୍ଥାନ ପୂର୍ଣ୍ଣମଧ୍ୟ ଶର୍କରାନ ଶାନ୍ତି ଶାନ୍ତି ସୁଶାନ୍ତି। ସ୍ଥାନ ପରମେଶ୍ୱର ତତ୍ର ବ୍ରହ୍ମ ତତ୍ର ଦେବାସ୍ତତ୍ର ଗତ ହୁତାସନ ଅଗ୍ନିତମ ଶୀତଳ ଭବ ଶାନ୍ତି ଭବ। ଛୋଟ ପାକିଟେ ପୁରା ଦେଉଛି, ତିନି ଚାରି ଦେଲା। ଜଳୁଥିଲେ ନିଭିଲା ନାହିଁ କେତେ ନୌକା। ନିଅ ସିନ୍ଦୁର ଲଗା ସବୁ। ତୁ ଭୋଗ ଖାଇକି ଯିବୁ ହେଲା। ସମସ୍ତେ ଟିକେ ଟିକେ ନଳ। ନା ଆଉ ଠାକୁର ପୂଜା ଆସେ ନା ମଣିଷ। ତୁ ଆଉ ନଡ଼ିଆ କଥାରେ କାହିଁ ଝୁଣା ଦେଲୁ? ଠିକ ଠିକ, ଆମେ ଅଛୁ। ଓଁ ଦେଦୀପ୍ୟମାନ ନୟନାଭିରାମ କସ୍ତୁରିକା ଗନ୍ଧମୟେନ ଦୁକ୍ତ ବିଭିନ୍ନ ଛୋଟ ଏରିଆ ଆଉ ଟିକେ ଲମ୍ବା କଥା। ଆବାହନ କ୍ଷମସ୍ୱ ପରମେଶ୍ୱର ଅପରାଧ ସହସ୍ରାଣି ହରିଶମୟା ମାତା ଚ ପିତା ତ୍ୱମେବ ତ୍ୱମେବ ବନ୍ଧୁ ଜଗାତ୍ତ୍ୱମେବ ତ୍ୱମେବ ବିଦ୍ୟାଂ ଦ୍ରବିଣଂ ଗୋଟେ ଫଟୋ ଉଠିଆ। ଶ୍ରୀରାମଦୂତ ହନୁମାନ। ଜୟ ଶ୍ରୀରାମ। ହଁ ଯା, ସେଇଠି ଯା, ଭୋଗ ଖାଇବି। ଗୋଟେ ଏଇଟା ନେଇଯା, ଆମେ ନଡ଼ିଆ ଦେଇକି ପଳେଇଛୁ, ନେଇକି ଯା ଗୋଟେ, ସେଇଥିରେ ଭୋଗ ଖାଇବୁ। କହିଥିଲା ଗଲା ଥର ସଡ଼େଇରେ ମଲା ଲୋକ ଖାଆନ୍ତି। ହେଇସା ଫୋପାଡ଼। ସଡ଼େଇରେ ଦିଆଯାଏ, ଲୋକ ମରିଗଲେ ସଡ଼େଇରେ ସେଠି ଦିଅନ୍ତି ଖାଇବା ପାଇଁ, ଆଉ କେତେ ମନା କରିକି ହାତରେ ଖାଇବ, ନହେଲେ କଦଳୀ ପତ୍ରରେ ଖାଇବ। ଭଲ ଲୋକ। ଦେଇଦେ।